अथ श्री पृथ्वी गीता एकादशोऽध्यायः पृथ्वी विश्वरूप दर्शन योगः। मानव उवाच हे जगद्धात्री पृथ्वी माते त्वया प्रोक्तं मया श्रुतं विश्वेकत्वस्य महात्म्यं हृदि मे समुपस्थितं श्रुत्वा तौ महान् भावं विभूतिश्च पृथग्विधाः दृष्टुमिच्छामि ते रूपं विश्वमेकं सनातनं यदि मन्यसे मया द्रष्टुं शक्यं तत्ते महद्वपु दर्शयस्व महादेवी विश्वरूपे मनोत्तमं। पृथ्वी माता उवाच पश्य मे पुत्रे दिव्यानि रूपाणि बहुधानि च नानावर्णाकृतिन्यघ अदृष्टानि पुरा त्वया नद्यः पर्वते शृङ्गाणि वनानि सागरस्तथा सर्वं पश्येक देहे मे मातृशक्तेः प्रकाशकम् आदित्यान् चन्द्रमसं चैव नक्षत्राणि गणानपि पश्येकत्र समायुक्तां मम देहे सनातने चराचरं जगत् सर्वं यदस्ति भवितापि च मम रूपे समग्रं तं पश्यादेकस्थमच्युतं न तु मा शक्यसे दृष्टं स्वचक्षुषा कदाचन दिव्यदृष्ट्यं ददाम्यहं पश्य मे योगमैश्वरम्। दिव्यमानव उवाच एवमुक्त्वा ततो देवी पृथ्वी विश्वधरा शुभा दर्शयामासे तद्रूपं दिव्यम् अद्भुतदर्शनम् अनेकवक्त्रे नयनं नानारूपे विभूषितम् अनन्तशक्ति सम्पूर्णा विश्वचेतने संयोत्तमं दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनं सर्वाश्चर्यमयं देवं विश्वतो मुखमव्ययम् यदि सूर्यसहस्रस्य भवेद्युगपदोद्गमं तादृशी सा भवेद्भासा तस्याः पृथिव्या महात्मनः। मानव उवाच तदा पश्यामि देवेशे तव देहे समाहितं विश्वमेते दशेशेण नानाभावसमन्वितं पर्वतान् मेककैलासान् हिमवन्तमहागिरिं सर्वान् पश्यामि ते देहे स्थैर्यसम्भान्यवस्थितान् गंगां सिन्धु सरस्वतीं नर्मदां च महानदीं त्वदीय शिरसा केशान्यव वहन्ति दिशो दशः महासागरे मगाधं ते हृदयं प्रतिभाति मे यत्र सर्वा नदी नद्यः प्रेम्णा यान्ति निरन्तरं वनानि च महाघोराणि रमणीयानि चापरे तेषु ते जीवनशक्तिः स्पन्दते मातृरूपिणी सिंहान् व्याघ्रान् गजान् अश्वान् पक्षिणो विविधान् तथा सर्वान् पश्यामि ते अङ्गेषु क्रीडमानान् यथा सुखं मानवान् विविधाकारान् नानाभाषा विचक्षणान् स्तुवत्तान्यव सर्वांश्च पश्यामि सर्वदर्शिनी बालान् वृद्धान् च यौनः स्त्रीपुंसो च पृथक् पृथक् त्वत्कृपया जीवनं यान्ति सर्वे मातः समाहिताः अतीतानागतं चैव वर्तमानं तथैव च एकत्र ते महादेवी दृश्यते कालमण्डले ऋतून् षड्मपि पश्यामि वस्त्रभूतान् तव प्रभो वसन्तादीन् शुभोद्भन्तान् नानावर्णविभूषितान् दिनरात्रि तव नेत्रे सूर्यचन्द्रो विभावसो कालचक्रं तव श्वासः स्पन्दन्ते विश्वजीवने तव नाभो जगद्बीजं तव गर्भे भविष्यताम् अनन्तजीवसंभारः शयानो दृश्यते मया आश्चर्यमिदमत्युग्रं रूपं ते लोकधारिणी दृष्ट्वा मे कम्पन्ते गात्रं हृष्यते च पुनः पुनः नान्तं पश्यामि ते रूपं न मध्यं न पुनः प्रभो अनन्ता विश्वमातारं सर्वतो अनन्तदर्शनां त्वमेव धात्री लोकानां
त्वमेव परिपालिका त्वमेव संहरन्ते पुनः सृजति मातृवते नमस्ते विश्वरूपाय नमस्ते विश्वधारिणी नमस्ते सर्वमात्रे च नमस्ते प्रेम रूपिणी पश्यामि देवे ते रूपे कालचक्रं सुदुर्जयम् येन लोकाः परिवर्तन्ते युगानां परिवर्तनेः ग्रहाणां पन्थान् मध्य पश्यामि दिव्यदर्शने यत्र सर्वं प्रवर्तेत ऋतस्य नियमेन च केचिदुत्पद्यते लोकाः केचित् नश्यन्ति कालतः नाशो नास्ति तु वस्तूनां केवलं रूपविक्रिया यथा बीजं पुनर्वृक्षो वृक्षात् बीजं पुनर्भवेत् एवं सृष्टिप्रवाहोऽयं नित्यं भवति मातरि दृश्यन्ते बहवो लोकाः ज्योतिष्मन्तो मनोहरा यत्र धर्मे रता नित्यं वसन्ति शुभकर्मणिम् अपरे च तमोयुक्ताः स्वार्थद्वेषे समन्विताः अज्ञानबन्धने वृद्धा दुःखचक्रे भ्रमन्ति ते तत्र पश्यामि हे मातः मानवान् विविधाशयान् केचिदुत्थाय गच्छन्ति प्रकाशस्य पदं शुभं केचित् लोभे वशाद् मूढाः पतन्त्यन्त्य अधोगतिः पुनः स्वकर्मफले संयुक्ताः स्वयमेव नयन्ति ताम् अथ पश्यामि ते रूपे महतीं परिवर्तनां यत्र भूमिर्मनोहारिणी ज्योतिरूपेण भासिते धर्मिष्ठा मानवाः सर्वे प्रेम भाव समन्विताः परस्परे हिते युक्ता देवतुल्या विभान्ति च न तेषु वैरभावोऽस्ति न युद्धं न च हिंसनम् सत्यं दया च शान्तिश्च जीवनस्य परं धनम् वृक्षा वनानि रूपाणि नद्यः स्वच्छजलान्विता हर्षेण पूरिता भूमिरे मंगलेः समलंकृता पशवः पक्षिणश्चैव निर्भया सन्ति सर्वदा मानवैर अनुकम्प्यन्ते मातृभावेन सर्वथा एवं दृष्ट्वा महद्रूपं विस्मयो मे महान् भूते किं रहस्यं महादेवी दृश्यते भवतो मया पृथ्वी माता उवाच हे पुत्रे पश्य यथा भावं सृष्टिरयं सनातनः परिवर्तने मात्रेण लोकयात्रा प्रवर्तते नाहं नश्यामि कालेन न जीवनमुपैति नाशम् रूपभेदो भवत्येव प्रकृतेः क्रीडनं यथा यदा धर्मो वर्धते लोके प्रेमे चाभिविराजते तदा जीवाः समुत्क्रान्तिं यान्ति प्रकाशमण्डलम् यदा लोभो अधिको भवेत् हिंसा मोहश्च वर्धते तदा दुःखानि जायन्ते शिक्षार्थं मानवेषु च सत्येन धार्यते विश्वं धर्मेण परिपाल्यते प्रेम्णां शोभां समायाते दयया जीवनं सुखं अतो मानव जातीनां कर्तव्यं परमं स्मृतं मातृभूमे परित्राणं सर्वभूते हितं तथा नद्यः पावन रूपेण रक्षाः श्रद्धा समन्विताः वनानि जीवनस्यासु पालयध्वं प्रयत्नतः अन्नं न नाशनीयं वे जलं न द्वेषणीयरम् एते मम प्रसादौ हि जीवनस्याधारभूतकौ यः करोति मदीयं कार्यं लोकमङ्गलकारकं स ते प्रियतमः पुत्रो नित्यं हृदि वसाम्यहम् यः सर्वेषु च भूतेषु मातृपुत्रे भावनं पश्यति स महाभागः मम ज्ञानं समश्नुते न केवलं स्तवेः पुत्र न केवलं नमस्कृते कर्मणा प्रेम युक्तेन तुष्यामि जगदम्बिका इदं ते विश्वरूपस्य रहस्यं परमं शुभं
श्रद्धया धार्यस्व त्वं लोकहित्यर्थमेव च। मानव उवाच नष्टमोहः प्रसादेन दृष्टरूपं मया तव करिष्ये वचनं मातः सर्वभूतहिते रतः। इति श्री पृथ्वी गीतायां पृथ्वी विश्वरूप दर्शन योग नाम 11वां अध्यायः। ओम धरादेव्यै नमः। ओम धरादेव्यै नमः। ओम धरादेव्यै नमः।